न्यासं कृत्वा ॐ ॐ हृदयाय नमः ॐ श्रीं शिरसे स्वाहा ॐ ह्रीं शिखायै वषट् ॐ ॐ कवचायुहम् ॐ श्रीं नेत्रत्रयाय वौषट् ॐ ह्रीं अस्त्राय फट् ॐ भूर्भुवस्वरोम् इति दिग्बन्धः अथाध्यानम् ध्यायेन्नित्यं महेशं रजतगिरिभं चारुचन्द्रावतंसं रक्ताकल्पोज्ज्वलाङ्गं परुषमृगवरा अभयहस्तं प्रसन्नं पद्मासेनं समतात्सुक अमरगणैः व्याघ्रचर्माम्बरं कृत्तिवाससं विश्वाद्यं विश्ववन्द्यं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रं नमामि। ॐ शम्भुः शिवो महादेवो नीलकण्ठो वृषध्वजः दक्षाध्वरहरो दक्षः कृतदानवभञ्जनः कपर्दी कालविध्वंसी कपाली करुणार्णवः शरणागतरक्षैक निपुणो नीललोहितः गिरीशो निर्भयो नित्यो नित्यतृप्तो निरामयः गम्भीरनिधनो भीमो भयङ्करभयापहः पुरन्धरादिगीर्वाण वन्द्यमानपदाम्बुजः संसारवैद्यः सर्वज्ञाः सर्वभेषजभेषजः मृत्युञ्जयः कृत्तिवासः त्र्यम्बकस्त्रिपुरान्तकः वृन्दारवृन्दवृन्दारो मन्दराचलमन्दिरः कुन्देन्दुहारनीहार हेरगौरसमप्रभः राजराजः सखः श्रीमान् राजीवायतलोचनः